अन्तकाले च मामेव अन्तकाले च मामेव अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् स्मरन् मुक्त्वा कलेवरम् स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावैः यः प्रयाति समद्भावैः यः प्रयाति समद्भावैः याति नास्त्यत्र संशयः याति नास्त्यत्र संशयः याति नास्त्यत्र संशयः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावैः याति नास्त्यत्र संशयः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावैः याति नास्त्यत्र संशयः अन्तकाले च मामेव स्मरन् मुक्त्वा कलेवरम् यः प्रयाति समद्भावैः याति नास्त्यत्र संशयः।